श्री परमात्मने नमः। संस्कृत भारत्याः जयपुर प्रान्तेन प्रवर्तितायां सत्कथा मंदाकिन्यां पंचमे प्रवाहे उपस्थितेभ्यः संस्कृतानुरागिभ्यः, संस्कृत सेवाव्रतिभ्यः, संस्कृत कार्यकर्तृभ्यः, संस्कृत शिक्षकेभ्यः, संस्कृतस्य अनागत विधातृभ्यः, श्रोतृभ्यः हार्दं स्वागतम्। ज्येष्ठान् अभिवन्द्य कनिवर्धिष्णून् अभिनन्द्य काञ्चित् कथां श्रावयामि। कथायाः शीर्षकं मया चिन्तितं षट् शिष्याः इति। के एते षट् शिष्याः? एतेषां कथा का? अस्याः कथायाः परिचयेन कित् प्रयोजनम् इत्येवं जिज्ञासाः भवतां स्युः। एतेषां षण्णां शिष्याणां विषये कदाचित् केचन श्रुतवन्तः, केचन ज्ञातवन्तः स्युः, परम् अहं मन्ये अनेके संस्कृतछात्राः इमां कथां न श्रुतवन्तः। तत्तादृशान् बहून् अनागतविधातॄन् मनसि निधाय कथाम् इमां वदितुम् इच्छामि। एतेषां षण्णां शिष्याणां चरित्रपरिचयेन युवानः संस्कृताध्ययनशीलाः, संस्कृताध्यापनपराः, भारतीयपरम्पराम् अनुसृत्य नवम् इतिहासं रचयितुं चिन्तयेयुरिति कामये। एतद्देशप्रसूतस्य सकाशाद् अग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः इति सूक्तम् अनुपालयेयुः इति कामये। विश्वसिमि एषा कथा न नूतना, अतीव पुरातना अस्ति। एते षट् शिष्याः ऋषिकुमाराः, युवानः, वेदाभ्यासपरायणाः, ब्रह्मनिष्ठाः, अर्थात् वेदानुकूलम् आचरणशीलाः इति। आगम्यतां संस्कृतकथा श्रूयताम्। भारद्वाजः सुकेशाः, शैब्यः सत्यकामः, गार्ग्यः सौर्यायणी, कौसल्यः आश्वलायनः, वैदर्भिः भार्गवः, कात्यायनः कबन्धी। पुनरेकवारं वदामि, कथायाः इमानि पात्राणि मुख्यानि। एते एव षट् शिष्याः ऋषिकुमाराः सन्ति। एतेषां नामानि अस्माभिः अवश्यं ज्ञातव्यानि, स्मरणीयानि च। भरद्वाजस्य पुत्रः सुकेशाः इति, अतः प्रथमः सुकेशाः। शैब्यः शिवस्य पुत्रः सत्यकामः, द्वितीयः सत्यकामः। गार्ग्यः गर्गगोत्रस्य गोत्पन्नः, तृतीयः सौर्यायणी। कौसल्यः कोसलदेशनिवासी आश्वलायनः। वैदर्भी विदर्भदेशवासी भार्गवः। कात्यायनः कत्य प्रपुत्रः कबन्धी। एवं एते षट् ऋषिकुमाराः कदाचित् एकीभूय ब्रह्मज्ञानप्राप्तिं कामयमानाः सद्गुरोः अन्वेषणं कृतवन्तः। कश्चित् सद्गुरुः आवश्यकः, यः ब्रह्मविद्यां बोधयितुं समर्थः, अस्मान् ब्रह्मविद्यां दत्त्वा सः अस्माकं ज्ञानं वर्धयेत्। तादृशः गुरुः आवश्यकः इति तस्य सद्गुरोः अन्वेषणम् आरब्धवन्तः। भाग्यवशात् ते पिप्पलादः इति महर्षिं दृष्टवन्तः। ब्रह्मतेजसा प्रकाशमानं महर्षेः मुखमण्डलं दृष्टमात्रेण एव ब्रह्मविद्यायाः विषये यदस्माभिः जिज्ञास्यते तदयं महर्षिः गुरुरूपेण अस्मान् बोधयिष्यति इति निश्चितवन्तः। विद्याविषयजिज्ञासूनां शिष्याणां सद्गुरुं निश्चेतुं काचित् शक्तिः सहजा भवति। सर्वोऽपि गुरुः भवितुं न शक्नोति।
गुकारः सदिति प्रोक्तो ऋकारो ज्ञानवाचक ब्रह्मज्ञानैक रूपत्वात् गुरुरित्यभिधीयते। पुनः वदामि, गुकारः सदिति प्रोक्तो ऋकारो ज्ञानवाचक ब्रह्मज्ञानैक रूपत्वात् गुरुरित्यभिधीयते। तथा तेषां राजकुमारः ऋषिकुमाराः जिज्ञासवः भूत्वा ते समिधः आदाय महर्षेः पिप्पलादस्य आश्रमं गतवन्तः। ब्रह्मविद्या ज्ञानाय गुरुरूपेण अनुग्रहीतुं पिप्पलाद महर्षिं प्रार्थितवन्तः। महर्षिः पिप्पलादः सहर्षं तेषां षण्णां प्रार्थनाम् अङ्गीकृत्य उक्तवान्, भवन्तः श्रद्धया ब्रह्मचर्येण तपसा संवत्सरकालम् अस्मिन् आश्रमे वसन्तु। अनुज्ञा लब्धा, आश्रमप्रवेशानन्तरं तेषां श्रुतेन शीलेन धिया नयेन च आकृष्टः महर्षिः पिप्पलादः तान् आहूय अवदत्, भो वत्साः, भवत्सु ब्रह्मजिज्ञासम्बद्धः कश्चनापि प्रश्नः यदि उत्पद्यते तर्हि निसङ्कोचं मां पृच्छतु। अहं समाधातुं संसिद्धो भवामि। ते च षट् शिष्याः ऋषिकुमाराः महर्षेः आज्ञां लब्ध्वा श्रद्धया ब्रह्मचर्यपालनपूर्वकं तपः कर्तुम् आरब्धवन्तः। महर्षेः संरक्षणे सह भूत्वा संवत्सर त्यागमयं जीवनं यापितवन्तः। ततः एकस्मिन् दिने तस्मिन् गुरुकुले आश्रमे प्रतिनित्यं सायंकाले प्रदोषकाले सर्वे शिष्याः गुरुं पदः उपविष्टाः भवन्ति। गुरुः ज्ञानचर्चां करोति, ज्ञानस्य वितरणं करोति। तादृशम् एकदिनम् आगतं, प्रतिनित्यम् इदं चलति स्म। एकस्मिन् दिने एतेषां षण्णां मध्ये यः कत्य ऋषेः प्रपौत्रः अस्ति कबन्धि, सः पिप्पलादं महर्षिम् अत्यन्तं विनयेन, गुरुदेव, मम काचित् जिज्ञासा अस्ति, तस्याः जिज्ञासायाः समाधानं वाञ्छामि, कृपया अनुगृह्णातु। सः उक्तवान् पिप्पलादः, पृच्छतां, कः सन्देहः, का जिज्ञासा वा प्रश्नः? अहं तु सर्वदा भवतः प्रीतवान्, यः कश्चनापि प्रश्नः भवति तर्हि प्रष्टव्यमिति। तदानीं कबन्धि पृच्छति, हे गुरुदेव, कुतः इमाः प्रजाः प्रजायन्त? कुतः इमाः प्रजाः प्रजायन्त? तच्छ्रुत्वा पिप्पलादः, वत्स, ब्रह्मदेवः सृष्टिं करोमीति संकल्पितवान्। तस्मात् संकल्पादेव सर्वं उत्पन्नमस्ति। संकल्पसिद्धये महा तपः कृतं, तत् तपश्शक्त्या एव, तया तपश्शक्त्या एव द्रव्यमय प्रकृतिः रयितुच्यते। प्राणः चेति मिथुन उत्पन्नमस्ति। प्राणः चेतनः, रयि शक्ति। दृश्यमानं जगत् प्राणरयितत्वाभ्यां सम्मिश्रितम् अस्ति। यः सूर्यः प्रत्यक्षमस्माभिः प्रतिनित्यं दृश्यते, स एव प्राणः अस्ति। अस्मिन्नेव सर्वेषां कृते जीवनदात्री चैतन्यशक्तिः वर्तते। तथैव चन्द्रमाः एव रयि अस्ति। समस्त प्राणिनां स्थूल शरीरस्य पोषणं चन्द्रमसः
शक्त्या एव भवति। अतः ज्ञातवन्तः रयि इत्युक्ते शक्तिः, प्राणः इत्युक्ते चेतना। सूर्य एव समस्त प्राणिनां प्राणः। प्राणी शरीरे वैश्वानराख्यः जठराग्निः अस्ति, सः सूर्येव अंशभूतः अस्ति। प्राण, अपान, सन, उदान, व्यान इति पंचसु प्रकारेषु प्राणः विभक्तः। सोऽपि सूर्य एव। वै प्रजापतिः, ततोह वै रेतः, तस्माद् इमाः प्रजाः प्रजायन्त। अन्नं वै प्रजापतिः, ततोह वै तद्रेतः, तस्मात् इमाः प्रजाः प्रजायन्त। अन्नं परमस्वरूपमस्ति। अन्नेन वीर्यम् उत्पद्यते, वीर्येण प्राणः उत्पद्यते। ये संतोत्पत्ति प्रजापति व्रतम् आचरन्ति, ये प्रजावृद्धिं कुर्वन्ति, येषु तपो ब्रह्मचर्यं प्रतिष्ठितं भवति, ते एव ब्रह्मलोकं गच्छन्ति। एवं अस्य प्रजाः कथम् अजायन्त? प्रजायन्त इत्युक्ते नाद्वै प्रजाः। एवं उत्तरं श्रुत्वा सः सन्ध्यासमयः अतीतः, सर्वे कार्यार्थं गताः। रात्रौ चर्चा आसीत्, मननमासीत्। सब्रह्मचारिणः उपविश्य चिन्तनं कृतवन्तः। कथं प्रजायन्त इति गुरुः उक्तवान्। तत्र अन्नं परब्रह्मरूपमिति ज्ञातं। सूर्यः एव अस्माकं देवः, स एव प्राणः, चन्द्रमा अस्ति। एवं सर्वं चिन्तनं मननं कृत्वा ते द्वितीयदिवसे सायंकाले पिप्पलादं परितः शिष्याः सर्वासीनाः यदा आसन्, भार्गवः, विदर्भदेशीयः भार्गवः गुरुं प्रश्नमकरोत्। हे गुरुदेव, भवान् एषा सृष्टिः प्रजापति ब्रह्मणः भूता इति कथितवान्। सृष्टौ पराकाष्ठां लब्धवान् अस्ति प्राणिः। भगवन्, कत्येव देवं देवाः प्रजां विधारयन्ते, कतर एतत् प्रकाशयन्ते, कः पुनरेषा वरिष्ठः? कति देवाः प्रजाः धारयन्ति, तेषु के प्रकाशयन्ति? येषां सर्वश्रेष्ठः इति मम जिज्ञासा अस्ति। तां जिज्ञासां भवन्तः एव, भवान् एव गुरुदेव शमयितुं शक्नोति। उत्तरम् उक्त्वा अनुगृह्णातु इति भार्गवः गुरुं प्रार्थितवान्। तच्छ्रुत्वा पिप्पलादः उक्तवान्, सर्वेषाम् आधारस्तु आकाशदेव एव, किन्तु तस्माद् उत्पद्यमानाः वायु, अग्निः, जलं, पृथिवी चत्वारो महाभूताः अपि शरीरधारणं कुर्वन्ति। स्थूल शरीरम् एतेभ्यः चतुर्भ्यः एव जायते। अतः शरीर धारक देवताः इति उच्यन्ते। पंच कर्मेन्द्रियाणि, पंच ज्ञानेन्द्रियाणि, अंतःकरणचतुष्टयम् इति चतुर्दश शरीरस्य प्रकाशकाः। ये सर्वे शरीरं धारयन्ति, प्रकाशयन्ति च। एवं शरीरं प्रकाशयन्तः ये देवाः मानेन परस्परं कलहम् आरब्धवन्तः। अहं श्रेष्ठ इति विवादः समाप्तः। तदा तेषां सर्वश्रेष्ठः प्राणः कथितवान्, अज्ञानात्
त्वं परस्परं भवन्तः विवादं मा कुर्वन्तु। कस्मिन् अपि शरीरस्य धारणाय शक्तिः नास्ति। अहमेव मां प्राणापान व्यान उदान रूपेषु चसु विभज्य आश्रयं यच्छन् धारयामि। परन्तु एतत् श्रुत्वा एतत् कथने ते देवाः न श्रद्धदाः अभूवन्। तदा प्राणः स्वप्रभावं नेतुम् अभिमानात् शरीरात् ऊर्ध्वम् उत्क्रामत्। तस्मिन् प्राणे उत्क्रामति सति तेनैव सह अन्ये देवाः अन्ये शरीरात् बहिः गन्तुम् आरब्धवन्तः। प्राणः पुनः शरीरं प्रविष्टवान्। तदा सर्वेपि शरीरं प्रविष्टाः। यदा मदानां राजा स्वस्थानात् उड्डयते तदा मक्षिकाः सर्वाः राजानमनुसरन्ति। तव प्राणे उत्क्रामति सर्वे देवाः उत्क्रमन्ते। तस्मिन् प्रतिष्ठमाने सर्वे प्रातिष्ठन्ते। सर्वे देवाः अवगतवन्तः, अरे प्राणः नास्ति चेत् वयं न स्मः, प्राणः अस्ति चेत् वयं स्मः। अतः देवाः सर्वेपि प्रीताः सह सर्वासां शक्तीनां कृते सर्वासां गतीनां कृते भवानेव आधारः। अस्माकं भवान् वरिष्ठः इति प्राणं स्तुतः। इति गुरोः मुखात् प्राणः एव श्रेष्ठः इति उत्तरं श्रुत्वा झटिति आश्वलायनः तृतीयं प्रश्नं पृष्टवान्। तस्यापि जिज्ञासा अभवत्। सर्वश्रेष्ठः प्राणः इति ज्ञानं दत्तवन्तः गुरवः, तर्हि कथं सः सर्वश्रेष्ठः? तर्हि एतस्य मनसि काश्चन जिज्ञासाः उत्पन्नाः। तासां जिज्ञासानां गुरोः पुरस्तात् उपस्थातुम् अनुमतिं प्रार्थितवान्। स्वामिन्, कुत्र प्राणो जायते? कथयति कथम् आयास्मिन् शरीरे? आत्मानं प्रविभज्य शरीरे कथं तिष्ठति? शरीरात् बहिर्गच्छति? पञ्चभौतिकं बाह्य कथं धारयति? मन इंद्रियादि अध्यात्मं कथं धारयति? पश्यतु, प्रश्न परंपरा अस्ति। एकेव प्रश्न, परन्तु उपोप प्रश्नान् योजयित्वा दीर्घं कृतवान्। कथं? कुत एष प्राणो जायते? कस्मात् प्राणः जायते? कथं कथम आयाति अस्मिन् शरीरे? आत्मानं प्रविभज्य, पंचदा इति उक्तवान् खलु भवान्। आत्मानं प्रविभज्य शरीरे कथं तिष्ठति? शरीरात् कथं बहिर्गच्छति? उदक्रमात् उदति भवान् उक्तवान्, बहिर्गतवान् इति। तर्हि कथं बहिर्गच्छति? पांचभौतिकं बाह्य जगत् कथं धारयति? मनः इंद्रियादि अध्यात्मं कथं धारयति? आश्वलायनस्य प्रश्नं श्रुत्वा मृदुलं पिप्पलादः, कुमार, अतिप्रश्नान् पृच्छसि। अतिप्रश्नान् इत्युक्ते कठिनान् प्रश्नान् पृच्छति इत्यर्थः। येन प्रकारेण भवान् प्रश्नं पृच्छति तं प्रकारं न अहं समाधानं यच्छेयम्। परन्तु अहं जानामि भवान् बुद्ध्या न पृच्छति। भवान् श्रद्धावान् अस्ति, वेदज्ञः अस्ति, अतः उत्तरं ददामि।
इति उदित्वा उत्तरं वदितुम् आरब्धवान्। एषः प्राणः आत्मनः जायते। प्रथमप्रश्नस्य उत्तरम्। एषः प्राणः आत्मनः जायते। सम्राट् महाराज भिन्न भिन्नेषु ग्रामेषु मण्डलेषु जनपदेषु पार्थक्येन पृथक् पृथक् अधिकारिणः नियुङ्क्ते कार्यविभजनं करोति। तथैव सर्वश्रेष्ठः प्राणः शरीरे स्वस्य भूतान् इतरान् प्राणान् पृथक् स्थानेषु नियोजयति। स्वयं मुख नासिकाभ्यां सञ्चरन् चक्षुश्रोत्रे तिष्ठति। एषः जीवात्मा वर्तते। हृदये आत्मा यावन्तं कालं निवसति तावन्तं कालं शरीरं धृत्वा तिष्ठति। उदानमार्गेण बहिः निर्गच्छति। अनेन प्रकारेण यः विद्वान् प्राणविषयकं रहस्यं जानाति तस्य सन्तानपरम्परा कदापि न नश्यति। उत्पत्तिम् आयतिं स्थानं विभुत्वं चैव पंचधा अध्यात्मं चैव प्राणस्य विज्ञाय अमृतमश्नुते। विज्ञाय अमृतमश्नुते। उत्पत्तिम् आयतिं स्थानं विभुत्वं चैव पंचधा अध्यात्मं चैव प्राणस्य विज्ञाय अमृतमश्नुते। इत्येवं पिप्पलादः प्राणस्य संदर्भे भारतस्य उत्तरं दत्तवान्। सौर्यायनी गोत्रोत्पन्नः तृतीयं प्रश्नम् अकरोत्। चतुर्थं प्रश्नम् अकरोत्। गुरुवर्य यस्मिन् मनुष्य शरीरे प्रगाढ निद्रावस्थायां के के स्वपन्ति के च जाग्रति। स्वप्नावस्थायां देवः स्वप्नान् पश्यति। निद्रावस्थायां सुखं कस्य भवति। सर्वे एते देवाः सर्वतो भावेन कस्मिन् भवन्ति। पुनः पृच्छामि। एतस्मिन् मनुष्य शरीरे प्रगाढ निद्रावस्थायां के के स्वपन्ति अथवा कानि इन्द्रियाणि स्वपन्ति कानि जाग्रति। स्वप्नावस्थायां कः देवः स्वप्नान् निद्रावस्थायां सुखं कस्य भवति। ते एते देवाः सर्वतो भावेन कस्मिन् स्थिता भवन्ति। पिप्पलाद गार्ग्यस्य जिज्ञासाः समाधानं वदितुम् आरब्धवान्। वत्स अस्तं गच्छतः सूर्यस्य मरीचयः किरणाः इत्यर्थः। मरीचयः यथा तेजोमण्डले एकीभवन्ति पुनः उदयतः सूर्यस्य किरणाः सर्वतः प्रसरन्ति तथैव निद्रावस्था सर्वाणि इन्द्रियाणि यः मनरूपदेवः अस्ति तस्मिन् एकीभवन्ति। अतः तस्मिन् समये जीवात्मा न न पश्यति न जिघ्रति न रसयते न स्पृशते न अभिवदते न आदत्ते न आनन्दयते विसृजते न यायते। यायते इत्युक्ते न चलति। सर्वेषाम् इन्द्रियाणां कार्यं सर्वथा संरोधनमाप्नोति। संरोधनम् इत्युक्ते लाक्डौन् इदानीं प्रचलदस्ति खलु। पञ्च प्राणाग्नयः एव जाग्रति। के
तस्य उत्तरं जातम्। इदानीं किरति च प्राणाग्नयः एव जाग्रति। स्वप्नावस्थायां एषः जीवात्मा सूक्ष्मेन्द्रियैश्च आत्मनः विभूतिम् अनुभवति। पूर्वं यत्र कुत्रापि यत्किञ्चित् वारं वारं दृष्टवान्, श्रुतवान्, अनुभूतवान्, तदेव स्वप्ने पुनः पुनः पश्यति, शृणोति, अनुभवति। निद्राकाले मनः उदानवायोर् अधीनं भवति। कस्य वायोः? उदानवायोः अधीनं भवति। तदा जीवात्मा मनसा स्वप्नं पश्यति, निद्रा जायमानं सुखम् अनुभवति। हे प्रिय, यथा पक्षिणः काले वासोवृक्षागत्य, वासोवृक्षः इत्युक्ते यस्मिन् वृक्षे नीडं परित्य पक्षिणः वसन्ति, सः वृक्षः वासोवृक्षः। अतः वासोवृक्षमागत्य सुखं तिष्ठन्ति, तथैव सर्वे मनः बुद्धि इन्द्रियाणि प्राणाश्च परमात्मनं सुखम् आश्रयन्ति। एवम् आत्मनः रूपं शाश्वतं गुरुमुखात् श्रुत्वा आत्मनः प्राप्ति साधनं किमिति शैब्यः सत्तमः गुरुवरं प्रश्नम्। अयं पंचमः प्रश्नः। हे गुरुदेव, मनुष्येषु यश्चनापि मृत्युपर्यन्तम् ओंकारम् उपास्य सः कथम् उच्यते? पुनः वदामि, मनुष्येषु कश्चनापि मृत्युपर्यन्तम् ओंकारम् उपास्ते सः कथमं लोकं जयति इति। पिप्पलादः वदति, भोः सत्यकाम, ओंकारः अपरं ब्रह्म चापि। यः मनुष्यः ओंकारस्य उपासनां करोति, सः परमात्मनः कमपि एकम् अङ्गं प्राप्नोति। पुरुषोत्तमं लक्ष्य यः पुनः निष्कामभावेन ओंकारस्य उपासनां करोति, सः विद्वान् जनः परब्रह्म पुरुषोत्तमं प्राप्नोति। अवगतवन्तः? यः पुरुषोत्तमं लक्ष्यीकृत्य निष्कामभावेन ओंकारस्य उपासनां करोति, सः विद्वान् जनः परब्रह्मणः परम पुरुषोत्तमं प्राप्नोति। ओम इति त्र्यक्षरं सम्पुटमस्ति। प्रणवो हि परं तत्त्वं, त्रिवेदं त्रिगुणात्मकं, त्रिदैवतं त्रिधामं च, त्रिप्रज्ञं त्रिरवस्थितं, त्रिमां च, त्रिकालं च, त्रिलिंगं कवयो विदुः। प्रणवो हि परं तत्त्वं, त्रिवेदं त्रिगुणात्मकं, त्रिदेवं त्रिधामं च, त्रिप्रज्ञं त्रिरवस्थितं, त्रिमात्रं त्रिकालं च, त्रिलिंगं कवयो विदुः। अकार उकार मकार त्रिमात्र उच्यते। प्रणवोपासनाम् एकमात्रेण ये कुर्वन्ति, तान् ऋग्वेद अभिमानिनः देवा पुनः मनुष्यलोके लब्धुम् अनुगृह्णन्ति। तथा मनुष्यलोके पुनर्जन्म लब्ध्वा तपसा ब्रह्मचर्येण ते कृतार्थाः भवन्ति।
अस्य फलं प्रापञ्चिकम् एतत् अ इत्यक्षरेण सूच्यते। उ इति यजुर्वेदमनुसृत्य यज्ञयागादि क्रतुः ओंकार मात्रेण ये उपासते तान् यजुर्वेदादिदेवाः चन्द्रमण्डलं नयन्ति। तत्र कञ्चित् कालं सुखम् अनुभूय क्षीणे पुण्ये पुनः मनुष्यलोकं प्रति निवर्तयन्ति। तृतीयम् अक्षरं म समवेदं सूचयति। त्रिमात्रेण ओंकारेण परमात्मानम् उपास्ते सः सर्पः त्वचामुक्तः तथा पापैः विनिर्मुक्तः कर्मबन्धमुक्तः भवति। सामवेदस्य श्रुतयं सूर्यमण्डलात् ब्रह्मलोकं पश्यतु। एकमात्र द्विमात्र त्रिमात्र फलं भिन्नं भवति। तिस्मात्राः मृत्युमत्यः प्रयुक्ताः अन्यः अनभिप्रयुक्ता क्रियासु बाह्याभ्यन्तर मध्यमासु सम्यक् प्रयुक्तासु न कंपते ज्ञः। ज्ञः इत्युक्ते एवं सुदीर्घकालं पंचानां सब्रह्मचारिणां जिज्ञासाः गुरुवर्यः शमितवान्। अन्ते सुतः भारद्वाजः प्रश्नमेनं पृष्टवान्। हे गुरो, कोसलदेशीयः राजपुत्रः हिरण्यनाभ इति सः माम् एकं प्रश्नं पृष्टवान्। हे भारद्वाज, किं भवान् कला प्रपूर्णः पुरुषः इति जानाति इति। अहम् उक्तवान्, हिरण्यनाभ, नाहं जानामि। यद्यहम् अवेदिशं तर्हि कथं न अवक्ष्यम्। ज्ञात्वा अपि यः तद्दोषेण सः समूलं विनश्यति। तस्मात् अनृतं न अर्हाति। तच्छ्रुत्वा सः प्रत्य गतवान्। अधुना तमेव प्रश्नं जिज्ञासया भवन्तं प्रार्थये पृच्छामि। कृपानमुक्त्वा अनुगृह्णात्। षोडश कला प्रपूर्ण पुरुषः कः? षष्ठः प्रश्नः। प्रश्नं श्रुत्वा पिप्पलादः उक्तवान्, सौम्य इत्युक्ते प्रिय। सौम्य, अस्मिन्नेव शरीरे सः पुरुषः वसति। तस्मिंश्च पुरुषे षोडश सन्ति। सः पुरुषः प्राणम् असृजत। प्राणात् खम वायु ज्योतिः आपः पृथिवी इंद्रियं मनो अन्नम् अन्नात् वीर्यं तपः मंत्राः कर्म लोकाः लोकेषु च नाम। एता एव षोडश कलाः समुद्रात् नद्यः यथा गच्छन्ति तां नामरूपे नष्टे भवतः समुद्र इति नामोच्यते। एवमेव एताः षोडश कलाः परमात्मानं तथैव विलीना भवन्ति। स पुरुष इति एकेन नाम्ना प्रोच्यते। स एषः कलाभिः रहितः नतः अमृतः एव आत्मा। यावदहम् आत्मज्ञानं जानामि, आत्मविद्यां जानामि, परमात्मनः विषये ब्रह्मविद्यां तां विद्याम् अहं भवद्भ्यः दत्तवान्।
नातः परमस्ति किंचित्। एवं ब्रह्म विद्या गुरोः पिप्पलाद महर्षेः सुविज्ञाय ते शिष्याः ऋषिकुमाराः गुरुं श्रद्धया अर्चयन्तः एव अस्माकं पिता एव अस्मान् अविद्यायाः हरं नीतवान्। भवान् परमर्षिः ज्ञानस्वरूपः भवते नमः। भूयो भूयः नमस्कारः। साष्टांगं प्रणिपत्य तदनुज्ञया आश्रमात् स्वस्थानं प्रति गतवन्तः। भोः श्रोतारः, धैर्येण कथां श्रुतवन्तः। भवतां धैर्याय धन्यवादः। अहं कथां येन बहु संक्षिप्तरूपेण उक्तवान्। भवन्तः जिज्ञासवः पिपठिषवः अवश्य अथर्ववेदस्य पिप्पलादशाखीय भागे कथितां प्रश्नोपनिषदं पठन् परिशीलयन्तु ज्ञानिनः भवन्तु। अस्याः इयं कथा अत्र समाप्तिः, परन्तु कथायाः मुख्यभूताः अंशाः षण्णां शिष्याणां नामानि, षण्णां शिष्याणां प्रश्नाः भवद्भिः पुनः स्मार्यन्ते, भवद्भिः पुनः स्मरणीयाः। किमर्थम्? एतेषां प्रश्नानाम् उत्तरं भवन्तः प्रश्नोपनिषद् पठन्तु, अवगच्छन्तु। अहं संक्षेपेण उक्तवान्। इदानीं प्रश्नान् एकवारम् आकर्षः। प्रथमः प्रश्नः कबद्धि कत्यऋषेः प्रपौत्र प्रश्न। कः प्रश्नः? कुतः इमाः प्रजायन्त? द्वितीयः प्रश्नः भार्गवः विदर्भदेशवासी। भगवन् कत्येव देवाः प्रजाः विधारयन्ते, कथेतत् प्रकाशयन्ते, परेषां वरिष्ठः इति। तृतीयः प्रश्नः आश्वलाय, कोसलदेशनिवासी। सः बहून् प्रश्नान् मेलयित्वा एकरूपेण पृष्टवान्। कथं? कुदेशप्राणो जायते, कथं याति अस्मिन् शरीरे, आत्मानं प्रविभज्य शरीरे तिष्ठति, शरीरात् कथं गच्छति, पञ्च भौतिकं बाह्य जगत् कथं धारयति, मन इन्द्रियात् अध्यात्मं कथं धारयति। चतुर्थः प्रश्नः सौर्यायणी गर्गगोत्रोत्पन्नः। तेन पृष्टः चतुर्थः प्रश्नः अस्ति, एतस्मिन् मनुष्य शरीरे प्रगाढ निद्रावस्थायां के स्वपन्ति, के स्वपन्ति, के च जागृति। स्वप्नावस्थायां कः देवः स्वप्नान् पश्यति, निद्रायां सुखं भवति। सर्वे एते देवाः सर्वतो भावेन कस्मिन् भवन्ति। सत्यकामः पंचमः प्रश्नः। शिवकुमारः सत्यकामः केषु यः कश्चनापि पर्यन्तम् ओंकारम् उपास्ते सः कतमं लोकं जयति। षष्ठः प्रश्नः सुकेतः भारद्वाजः भरद्वाजस्य पुत्रः षोडशप्रपूर्णः पुरुषः कः। एवं भवन्तः इमान् प्रश्नान् पुनरेकवारं शृण्वन्तु। मदीयध्वन्यं पौनःपुन्येन शृण्वन्तु। प्रश्नान् सम्यक् अवगच्छन्तु। प्रश्नोपनिषदः पुस्तकम् अवलोकयन्तु, अनुभवन्तु। भवन्तः शिष्या इव नवाः शिष्याः भवन्तु। अस्याः कथा अपरं शीर्षकं किमिति चिन्तयन्तु। अतः
वयम् अनेन अस्याः कथायाः समाप्तिं कुर्मः। सर्वे भवन्तिनः, सर्वे निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्तिः। जयतु संस्कृतं, जयतु भारतम्।